आत्मानवस्थितौ चक्नो प्राकृतात्मानो न पश्यन्ति चेतसः। यदादित्वं गतं तेजो जगदभासयतेऽखिलं यच्छन्द्रामसि यच्चाग्नौ तत्तेजो विद्धि मामगौ। कामा विश्वज भूतानि धारयामहमोजसा पुष्णामि चौषधिः सर्वा सोमभूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः। प्राणपानः समायुक्ता पचमन्यं चतुर्विधं सर्वश्च चाहं हृदि सन्निविष्टो मतस्पतिज्ञानपपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेद चाहं द्वावैमो पुरुषो लोके क्षरश्चाक्षर एव च। क्षरः सर्वाणि भूतानि कुतस्थोऽक्षर उच्यते। उत्तमा।